सर्वेभ्यो नमो नमः। मम नाम प्रेरणा। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरे साहित्य विद्याशाखायाम् अध्ययनरता अस्मि। अद्य मम विषयः वर्तते नायकस्य स्वरूपं तस्य भेदाश्च। संस्कृतसाहित्यशास्त्रे काव्यस्य नाट्यस्य वा त्रयः प्रमुखाः आधाराः सन्ति: वस्तु, नेता, रसश्च। एतेषु नेता अर्थात् नायकस्य स्थानं सर्वाधिकं महत्त्वपूर्णं वर्तते, यतोहि सम्पूर्णं कथावस्तु नायकस्य परितः एव भ्रमति, तथा च रसस्य निष्पत्तिः अपि नायकस्य माध्यमेन एव भवति। नयति काव्यफलं प्रापयति इति नायकः इति व्युत्पत्त्या स्पष्टं भवति यत् यः काव्यस्य फलं प्रति कथां नयति सः एव नायकः कथ्यते। आचार्य भरतमुनिना नाट्यशास्त्रे नायकस्य प्रकृतीनां विस्तृतं विवेचनं कृतं वर्तते, यस्य अनुसरणम् आचार्य धनञ्जय विश्वनाथादिभिः आचार्यैः स्वग्रन्थेषु कृतम्। प्रकृति आधारेण चत्वारः मुख्यभेदाः सन्ति नायकस्य। प्रथमः धीरोदात्तः नायकः। अयं नायकः सर्वेषु भेदेषु सर्वश्रेष्ठः, गुणवान्, आदर्शभूतश्च मन्यते। सः सत्त्वगुणप्रधानः अपि भवति। लक्षणं महासत्त्वोऽतिगम्भीरः, क्षमावान् विकत्थनः, स्थिरो निगूढाहङ्कारो, धीरोदात्तो दृढव्रतः। अस्य श्लोकस्य विस्तृतव्याख्या वर्तते: धीरोदात्तनायकः महासत्त्वः भवति, अर्थात् सः अत्यन्तं बलवान् भवति। सः गम्भीरः भवति, अर्थात् सुखदुःखयोः समानः तिष्ठति। सः क्षमावान् भवति, शत्रुप्रति अपि दयाभावं धारयति। तस्य एकः प्रमुखः गुणः अविकथनः वर्तते। सः कदापि स्वमुखात् स्वस्य प्रशंसां न करोति। रामायणे भगवान् श्रीरामः अस्य भेदस्य उत्कृष्टतमम् उदाहरणं वर्तते। द्वितीयः नायकः धीरोदात्तः नायकः। अयं नायकः रजोगुणप्रधानः भवति। सः वीरः तु भवति, परन्तु तस्य स्वभावे उग्रता, अहङ्कारश्च दृश्यते। लक्षणं दर्पमात्सर्यभूयिष्ठः, मायाछद्मपरायणः, धीरोदात्तस्त्वहङ्कारी, चपलः, क्रोधनो विकत्थनः। उदाहरणं वेणीसंहारनाटके भीमसेनस्य चरितं धीरोदत्तम् अस्ति, तथैव महावीरचरितस्य परशुरामः अपि अस्यां श्रेण्याम् आगच्छति। तृतीयः नायकः धीरललितः नायकः। अयं नायकः सुकुमारप्रकृतेः भवति। सः सामान्यतः शृङ्गारप्रधानकाव्येषु दृश्यते। लक्षणम् अस्ति निश्चिन्तो धीरललितः, कलासक्तः, सुखी मृदु। उदाहरणं रत्नावली नाटिकायाः नायकः वत्सराज उदयनः। चत्वारः नायकः धीरप्रशान्तनायकः। लक्षणं सामान्यगुणयुक्तस्तु धीरप्रशान्त उच्यते। उदाहरणं मृच्छकटिकस्य चारुदत्तः, मालतीमाधवस्य माधवः च। एवं प्रकारेण वयं पश्यामः यत् संस्कृतसाहित्यशास्त्रे नायकस्य वर्गीकरणम् अत्यन्तं वैज्ञानिकं विस्तृतं च भवति। नमो नमः।